वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यो नमः। शुद्धिकौमुदी वर्गे एषा अस्ति त्रयोदशी कक्षा। पूर्वतनकक्ष्यायां वयं जनगणतिः इति शब्दस्य प्रयोगः न करणीयः, जनगणना इत्येव वक्तव्यम् इति तावत्पर्यन्तं पठितवन्तः। इदानीम् अग्रिमस्य शब्दस्य चिन्तनं क्रियते। शुद्धिकौमुदी पुस्तके पृष्ठसङ्ख्या अस्ति 54। 54तमे पृष्ठे अस्ति बहवः इति रूपं दत्तमस्ति। अनन्तरमस्ति बहवः महिलाः शास्त्राध्ययने उत्सुकाः दृश्यन्ते इति वाक्यं दर्शितम् अस्ति। बहवः महिलाः शास्त्राध्ययने उत्सुकाः दृश्यन्ते। प्रश्नः उत्पन्नः भवति, बहवः इति पुल्लिङ्गशब्दः खलु, पुल्लिङ्गशब्दस्य रूपं खलु इति। ग्रन्थकारः लिखति बहवः इति न दोषाय। बहुशब्दस्य पुंसि बहुवचने बहवः इति रूपं भवति, सत्यमेव। स्त्रियामपि बहवः इति रूपम् अस्ति। वयं सामान्यतः किं चिन्तयामः इति चेत् पुल्लिङ्गे बहुः, बहु, बहवः इति रूपाणि, नपुंसकलिङ्गे बहु, बहुनि, बहूनि इति रूपाणि, स्त्रीलिङ्गे बह्वी, बह्व्यौ, बह्व्यः इति रूपाणि इति सामान्यतः वयं चिन्तयामः। तत् साधु एव, तत्र दोषः नास्ति। किन्तु बहवः इति स्त्रीलिङ्गे अपि रूपम् अस्ति। पुल्लिङ्गस्त्रीलिङ्गयोः रूपभेदः द्वितीया बहुवचनान्तात् आरभ्य ज्ञायते। बहुः, बहु, बहवः पुल्लिङ्गे, बहुः, बहु, बहवः स्त्रीलिङ्गेपि। किन्तु पुल्लिङ्गे द्वितीयाविभक्तौ रूपाणि भवन्ति बहुं, बहु, बहून्। अनन्तरं तु बहुना, बहुभ्यां, बहुभिः। तेन क्रमेण शम्भुशब्दः यथा अस्ति तथा रूपाणि भवन्ति। किन्तु स्त्रीलिङ्गशब्दः यः अस्ति बहुः, बहु, बहवः, बहुं, बहु, बहूः स्त्रीलिङ्गे रूपं भवति। पुल्लिङ्गस्त्रीलिङ्गयोः रूपभेदः द्वितीया बहुवचनान्तात् आरभ्य ज्ञायते। तावत्पर्यन्तं तु रूपाणि समानानि, भेदः न ज्ञायते। चिन्त्यतां, स्त्रीलिङ्गशब्दः बहुशब्दः यथा धेनुशब्दः अस्ति तथैव। तृतीयाविभक्तौ धेन्वा, धेनुभ्यां, धेनुभिः, तथैव बह्वा, बहुभ्यां, बहुभिः। तेनैव क्रमेण अग्रे रूपाणि भवन्ति। तावत्पर्यन्तं नाम द्वितीया बहुवचनपर्यन्तं समानं रूपम्। द्वितीया बहुवचनान्ते पुंसि बहून् इति रूपं, स्त्रियां बहुः इति रूपम्। एवम् अग्रेपि रूपाणि अस्माभिः बोद्धव्यानि। बहुशब्दात् स्त्रियां विकल्पेन ङीष् प्रत्ययः विधीयते। बह्वादिभ्यश्च इति सूत्रेण ङीषि कृते सति
बह्वी इति रूपमस्ति। अतः बह्वी बह्व्यौ बह्व्यः इति रूपं तु अस्ति एव। तत्र अस्माकं तु सामान्यतः संशयः एव न भवति। किन्तु स्त्रीलिङ्गेपि बहुः बहु बहवः इति रूपाणि सन्ति इति कदाचित् न ज्ञायते। तदर्थं विशेषतया स्मारणं कृतमस्ति। ङीष् अभावे तदभावे, नाम ङीषः अभावे बहुः इति रूपं स्त्रीलिङ्गेपि। केचन बहुशब्दस्य स्त्रियां बह्वी इत्येव रूपम् इति भावयन्ति। कश्चन कदाचित् अत्र बहवः बालिकाः सन्ति इति वाक्यं वदति चेत् तेन दोषः कृतः अस्ति। बह्व्यः बालिकाः सन्ति इति वक्तव्यमासीत् इति परिष्कारं कुर्युः कदाचित्, किन्तु तथा न करणीयम्। बह्वी इत्येव रूपमिति केचन भावयन्ति, अतः बहवः इति रूपं पुंसि एव इति तेषां भ्रान्तिः। ङीष् विकल्पेन इति ते विस्मरन्ति। विकल्पेन अस्ति इति कारणतः यदि ङीष् न याति तर्हि तु बहुः इति स्त्रीलिङ्गेपि रूपं भवति एव, बहुवचने बहवः इति भवति एव रूपम्। अतः वयं निस्सङ्कोचतया बहवः महिलाः अत्र सन्ति इत्यादि प्रयोगं कर्तुं शक्नुमः। अतीव प्राथमिकान् अभ्यासिनः मनसि निधाय अहम् एतदपि वदामि, एतादृशप्रसङ्गेषु समासकरणेन अस्माकं समस्या परिहृता भवति। अस्यां सभायां बहुजनाः सन्ति, बहुमहिलाः उपविष्टाः सन्ति। एवं यदि वदामः, समस्तस्य पदस्य प्रयोगं यदि कुर्मः तर्हि अस्माकं समस्या परिहृता भवति। अतः एषः मार्गः अपि अस्माभिः चिन्तयितुं शक्यः। अनन्तरमस्ति केचन शब्दाः सन्ति। एतेषां शब्दानामपि द्विविधं रूपं भवति। स्त्रीलिङ्गे वयं कदाचित् न जानीयाम। यथा अस्ति मृदुशब्दः। पुल्लिङ्गे मृदुः मृदु मृदवः इति रूपाणि वयं जानीमः। स्त्रीलिङ्गे मृद्वी इति रूपम् अस्माभिः ज्ञातमस्ति। नपुंसकलिङ्गे मृदु मृदुनि मृदूनि इति रूपाणि अपि वयं जानीयाम। किन्तु स्त्रीलिङ्गेपि मृदुः इत्यपि रूपं भवति इति न विस्मर्तव्यम्। मृतुः मृदुः मृद्वी रूपद्वयमस्ति। पुरतः काचित् लता दृश्यते, एषा लता मृदुः अस्ति अथवा एषा लता मृद्वी अस्ति। बालिका अस्ति, लघुबालिका, एषा बालिका मृदुः बालिका अथवा मृद्वी बालिका, द्वयमपि वक्तुं शक्यम्। एवमेव लघुः लघ्वी, लघ्वी समस्या अस्ति, तस्मिन्नेव अर्थे लघुः समस्या अस्ति। अद्य कक्षायां लघ्वी परीक्षा कार्यते, लघुः परीक्षा कार्यते। उभयतापि प्रयोगः कर्तुं शक्यः। स्त्रीलिङ्गेपि लघुः इत्यस्ति, लघुः इति पुल्लिङ्गे एव इति भ्रमः न करणीयः। लघुः इत्यपि अस्ति, लघ्वी इत्यपि अस्ति। गुरुः गुर्वी। पूर्वं यदा गुरुशब्दस्य विषये विचारः प्रवृत्तः आसीत् तदा मया स्मारितमासीत्, गुरुशब्दः विशेषणमपि भवितुमर्हति। यदि विशेषणं भवति तर्हि गुरुः भारः। एवमेव भारः इत्यर्थे धूः इति शब्दस्य प्रयोगः यदि क्रियते,
गुर्वीधूः इति कालिदासस्य प्रयोगः स्मारितः आसीत्। तत्र गुर्वीधूः इत्यपि वक्तुं शक्यते, गुरुः धूः इत्यपि वक्तुं शक्यते। किमर्थमिति चेत् गुरुशब्दः गुरुः इति स्त्रीलिङ्गे तदपि रूपम् अस्ति एव। अनन्तरमस्ति पटुः पट्वी। एषा बालिका पटुः अस्ति, पट्वी वा अस्ति। बालकः पटुः अस्ति, तत्र तु पट्वी इति न वक्तव्यमेव, बालकः पटुः एव अस्ति। बालिका पट्वी अस्ति, पटुः वा अस्ति, द्वयमपि शुद्धम्। एवमेव अत्र एतावन्तः एव शब्दाः पुस्तके दत्ताः सन्ति। तत्सदृशाः अन्येपि केचन शब्दाः भवितुम् अर्हन्ति। यथा चारु इत्येकः शब्दः अस्ति। चारुः सुन्दरः इत्यर्थे चारुः इत्यस्ति। स्त्रीलिङ्गे तु चार्वी इति तु भवति, नपुंसकलिङ्गे तु चारु इत्यस्ति। अतः बालिका या अस्ति सा चार्वी बालिका, एवमेव चारुः बालिका इत्यपि वक्तुं शक्यते। अतः एतादृशेषु शब्देषु रूपद्वयमपि भवति। एकत्र ईकारः भवति ङीष् इति कारणतः, अन्यत्र तु पुल्लिङ्गे यथा रूपं भवति तथैव भवति, प्रथमाविभक्तौ द्वितीयाविभक्तौ द्विवचनपर्यन्तम्। एतदस्माभिः अवश्यं स्मर्तव्यम्। अग्रिमः विषयः अस्ति हलन्ताः अपि केचन शब्दाः आकारान्ततां प्राप्नुवन्ति कदाचित्। वस्तुतः सः शब्दः अस्ति हलन्तः शब्दः, अन्ते हल् वर्णः अस्ति, तथापि कदाचित् तादृशाः शब्दाः आकारान्तत्वं प्राप्नुवन्ति। कथम्? उदाहरणानि दर्शितानि सन्ति। वाक् इति शब्दः अस्ति। संस्कृतं नाम दैवी वाक् इति वयं वदामः एव। वाक् इति हलन्तः शब्दः, किन्तु तस्य वाचा इति आकारान्तशब्दः अपि भवितुमर्हति। संस्कृतवाचा अस्ति इति वक्तुं शक्नुमः। एवमेव दिक् शब्दः, दिक् दिशौ दिशः इति रूपाणि भवन्ति। एषा पूर्वा दिक्, एषा पश्चिमा दिक् इति वयं व्यवहारं कुर्मः। तथैव दिशा इत्यपि प्रयोगः अस्ति। एषा पश्चिमा दिशा, एषा पूर्वा दिशा, तां दिशामहं गच्छामि, दिशं गच्छामि, उभयतापि भवितुमर्हति। दिक् दिशौ दिशः, दिशं दिशौ दिशः। स्त्रीलिङ्गे आकारां तत्त्वे सति दिशा दिशे दिशाः, दिशां दिशे दिशाः, उभयतापि प्रयोगः युज्यते। एवमेव रात्रिः इत्यर्थे निट् इत्येकः शब्दः अस्ति। निट् निशौ निशः, एते सर्वेपि हलन्ताः शब्दाः सन्ति। निट् निशौ निशः इति बहुवचनं, किन्तु तस्य एव शब्दस्य निशा इत्यपि रूपमस्ति। निशा इत्यपि शब्दः अस्ति। अतः अहं निशि बहिः गच्छामि अथवा निशि गृहे एव तिष्ठामि इत्यस्मिन् अर्थे अहं निशायां गृहे एव तिष्ठामि इत्यपि वाक्यप्रयोगः शुद्धः एव। रूपद्वयमस्ति निट् निशा इति। तथैव तिथीनां विषये वयं वदामः। तत्र प्रथमा तिथिः अस्ति प्रतिपत्। प्रतिपत् तस्य अन्यदपि रूपमस्ति प्रतिपदा इत्यपि एकः शब्दः अस्ति। अतः अद्य का तिथिः
इति प्रश्ने कृते सति अद्य प्रतिपत्तिथिः अस्ति अथवा अद्य प्रतिपदा तिथिः अस्ति। उभयतापि प्रयोगः उचितः भवति। किमपि पूजा कार्यादिकं कुर्मः चेत् आरंभे संकल्पं कुर्वन्ति, तदा तिथेः उल्लेखं कुर्वन्ति। अद्य प्रतिपदि तिथौ अथवा समासः यदि क्रियते प्रतिपत्तिथौ, एवमेव विभागं कृत्वा प्रतिपदा शब्दस्य प्रयोगः क्रियते चेत् अद्य प्रतिपदायां तिथौ इति वक्तव्यम्। तत्र तत्र भ्रमवशात् प्रतिपद्यायां तिथौ इत्यपि श्रूयते, किन्तु सः दोषः एव। अतः अद्य प्रतिपदि तिथौ अथवा समासः क्रियते चेत् प्रतिपत्तिथौ अथवा प्रतिपदायां तिथौ, तत्रापि समासः क्रियते चेत् प्रतिपदातिथौ एतां पूजां करिष्ये इति संकल्पकरणम्। एवम् अस्य प्रयोगः करणीयः। तथैव अन्यः शब्दः अस्ति संपत् शब्दः। संपत्, संपदौ, संपदः इति रूपाणि वयं जानीमः एव। एवमेव संपदा इत्यपि शब्दः अस्ति। विपदौ विपदः, विपदा इत्यपि शब्दः अस्ति। तादृशम् अन्यदपि उदाहरणमस्ति सरित् शब्दः। सरित्, सरितौ, सरितः। उत्तरप्रदेशे गंगा सरित् प्रवहति, गंगा सरिता प्रवहति इत्यपि वक्तुं शक्यते। सरित् इति हलन्तः शब्दः यथा अस्ति तथैव सरिता इत्यपि शब्दः अस्ति। किमर्थम् अत्र प्रमाणं किम् इति यदि पृच्छ्यते, श्लोकः दर्श्यते ग्रन्थकारेण। वष्टिभागुरिरल्लोपम् अवाप्योरुपसर्गयोः आपं चैव हलन्तानां यथा वाचा निशा दिशा इति श्लोकः अस्ति। कः अर्थः अस्य इति चेत्, भागुरिः इति कश्चन वैयाकरणः आसीत्। वयम् अस्मादृशाः सामान्याः अध्येतारः बहून् वैयाकरणान् न जानीयाम कदाचित्। पाणिनिः, वररुचिः, पतञ्जलिः एवं कानिचिदेव नामानि वयं जानीयाम, किन्तु बहवः वैयाकरणाः आसन्। पाणिनेः अष्टाध्याय्याः सूत्राणां कारणतः एव बहूनां ज्ञानं भवति। यथा अवङ्स्फोटायनस्य इति एकं सूत्रमस्ति। स्फोटायनः इति कश्चन वैयाकरणः आसीत्। लोपशाकल्यस्य, शाकल्यः इति कश्चन वैयाकरणः आसीत्। तथैव वासुपि आपिशलेः, आपिशलिः इति कश्चन वैयाकरणः आसीत्। इत्येवं बहूनां नामानि पाणिनिसूत्रेभ्यः एव ज्ञायन्ते। तत्सदृशाः बहवः वैयाकरणाः आसन्नेव। व्याढिः, तथैव शर्ववर्मा इत्यादयः बहवः वैयाकरणाः आसन्। तत्सदृशः कश्चन वैयाकरणः भागुरिः। सः भागुरिः वष्टि, वष्टि शब्दस्य अर्थः दर्शितः अस्ति इच्छति। भागुरिः एवम् इच्छति, तस्मिन् मते एवं भवति, सः इच्छति। किम् इच्छति इति चेत्, अव तथा अपि इत्येतयोः उपसर्गयोः, अवाप्योः, अव अपि इत्येतयोः उपसर्गयोः
अलोपः, अकारस्य लोपः भवति। प्रसिद्धम् इदम् उदाहरणमस्ति। कुमारसम्भवस्य प्रथमः श्लोकः अस्ति। अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः पूर्वापरौ तोयनिधि वगाह्य स्थितः पृथिव्या इव मानदण्डः। तस्मिन् श्लोके वगाह्य इति रूपस्य प्रयोगः कृतः अस्ति। कः अर्थः वगाह्यः इति चेत् वस्तुतः अत्र अव इति उपसर्गः, गाः धातुः अनन्तरं ल्यबन्तं रूपम् अस्ति, अतः अवगाह्य इति रूपं सिद्धं भवति। किन्तु भागुरिमते अकारस्य लोपः भवति, तस्मात् कारणात् वगाह्य इति रूपं सिद्धं भवति। कालिदासेन तस्य रूपस्य प्रयोगः कृतः अस्ति। अतः भागुरिमते अकारस्य लोपः इत्यस्य उदाहरणम्, अव इति उपसर्गे अकारस्य लोपः इत्यस्य तदुदाहरणं दर्शितम्। अपि इति उपसर्गः अस्ति चेत् तत्रापि अकारस्य लोपः भवति इत्युक्तम्। प्रसिद्धम् इदम् उदाहरणमस्ति। विशेषतः वयं दैनन्दिन उपयोगं कुर्मः। बालः द्वारस्य उद्घाटनं करोति। सार्थकशब्दं वदतु इति वदामश्चेत् बालकः द्वारस्य पिधानं करोति इति वदामः। उद्घाटनम् इत्यस्य विरुद्धार्थकः शब्दः अस्ति पिधानं। पिधानम् इति रूपं कथं सिद्धम् इति चेत् अत्रापि वस्तुतः अपि इति उपसर्गः। धान्य धारणे धातुः अपि उपसर्गः, धान्य धातुः, तस्य अनन्तरं ल्युट् प्रत्ययः, तस्य अन इति आदेशः भवति, पिधानम् इति रूपं सिद्धम् अभवत्। इत्युक्ते पिधानम् इत्यत्र वस्तुतः अपिधानम् इति भवेत्। एतदपि प्रसिद्धम् उदाहरणं स्मरामि। हिरण्मयेन पात्रेण सत्यस्यापिहितं मुखम्। सत्यस्य मुखम् अपिहितम् अस्ति। तत्र तु वस्तुतः अपि इति अकारः श्रूयते, अर्थकथनसमये पिहितम् अस्ति इति वयं वदामः। किमर्थम् इति चेत् अकारः तत्र लुप्तः न दृश्यते। सामान्यतः भागुरिमते चेत् अकारस्य लोपः भवति। अतः अपिधानम्, अकाररहितं रूपं पिधानम् इति सिद्धम् अभवत्। प्रकृतम् अनुसरामः। सोऽयं भागुरिः अग्रे किं वदति इति चेत् हलन्तानां शब्दानाम् आपञ्च वष्टि। हलन्ताः ये शब्दाः सन्ति तेषां शब्दानाम् आबन्तत्वमपि वदति। उदाहरणानि अपि दर्शितानि सन्ति। तस्मात् एव कारणात् वाक् इति स्थाने वाचा इति रूपं, निट् इति स्थाने निशा इति रूपं, दिक् इति स्थाने दिशा इति रूपम्। एवं रूपद्वयमपि भवति, द्वयमपि साधु एव। एतदस्माभिः स्मर्तव्यम्। एवं शुद्धिकौमुदी ग्रन्थे तृतीयः अध्यायः समाप्तः। अनन्तरमस्ति चतुर्थः अध्यायः। पृष्ठसङ्ख्या अस्ति 55। आरम्भे सुबन्तानां विषये चिन्तनं प्रवर्तितम् अस्ति। जीवने तत्त्वस्य प्राधान्यता स्यात्। परिशीलनाय एतद्वाक्यं स्वीकृतमस्ति। जीवने तत्त्वस्य प्राधान्यता स्यात्। किन्तु प्राधान्यता इति अपशब्दः। प्राधान्यम् इति अथवा
प्रधानता इति वा प्रधानत्वम् इति वा प्रयोक्तव्यम्। त्रिविधानि रूपाणि प्रयोक्तुं शक्यन्ते। प्राधान्यम् इति, प्रधानता इति, प्रधानत्वम् इति वा प्रयोगः कर्तुं शक्यते। विवरणं लिखितमस्ति अग्रे। प्राधान्यम् इत्यत्र भावार्थे शञ् प्रत्ययः, प्रधानस्य भावः प्राधान्यम् इति रूपं सिद्धं भवति। प्रधानत्वम् इत्यत्र त्वप्रत्ययः, भावार्थे एव, तस्य भावस्त्वतलौ इति किमपि सूत्रमस्ति। सो प्रधानता इत्यत्र तल् प्रत्ययः भावार्थे, प्रधानत्वम् इत्यत्र त्व, प्रधानता इत्यत्र तल् प्रत्ययः। एवं भावार्थे त्रयः प्रत्ययाः विहिताः सन्ति। शञ्, त्वा, तल् इति त्रयः प्रत्ययाः सन्ति। एकस्मिन्नेव अर्थे प्रत्ययद्वयस्य प्रसक्तिः नास्ति। इत्युक्ते एकस्मिन् अर्थे एकः प्रत्ययः आगतः, तदनन्तरं तस्मात् यत् रूपं सिद्धं भवति तदुपरि पुनः तस्मिन् अर्थे अन्यः प्रत्ययः नायाति। एकस्मिन्नेव अर्थे प्रत्ययद्वयस्य प्रसक्तिः नास्ति। किन्तु लोके प्रमादवशात् भावार्थकस्य प्रत्ययद्वयस्य योजनं कृतं दृश्यते। अत्र यथा अस्मिन् उदाहरणे कथमं किं कृतमम् इति चेत् अत्र प्रधानस्य भावः प्राधान्यम्, पुनः प्राधान्यस्य भावः प्राधान्यता इति वक्तव्यं स्यात्। एवं समाने अर्थे प्रत्ययद्वयस्य योजनं कृत्वा अशुद्धस्य रूपस्य प्रयोगः क्रियते, किन्तु एवं न कर्तव्यम्। यथा प्राधान्यता इत्युक्तमस्ति तादृशानि अन्यानि अपि कानिचित् रूपाणि। प्रथमम् अशुद्धं रूपम् उच्यते, अनन्तरं शुद्धं रूपमपि उच्यते। शुद्धमेव अस्माभिः ग्राह्यम्, अशुद्धं तु त्यक्तव्यं, किन्तु ज्ञातव्यं। किमर्थमिति चेत् एषु दिनेषु अस्माकं मातृभाषासु सामान्यसम्भाषणे, विशिष्य वर्तमानपत्रिकाः, वार्तापत्रिकाः याः सन्ति तासु यदा लिख्यते एतादृशरूपाणां प्रयोगः भूरिशः क्रियते, प्राधान्यता इत्यादीनाम्। अतः ज्ञातव्यं, तदर्थम् एतानि रूपाणि श्राव्यन्ते। वैशिष्ट्यता इति अशुद्धं वैशिष्ट्यम्। वयमेव कार्यक्रमेषु वदामः संस्कृतभाषायाः महती वैशिष्ट्यता अस्ति इति वदामः। न वक्तव्यं, संस्कृतभाषायाः वैशिष्ट्यम् अस्ति। सर्वैः अस्माभिः प्रयत्नेन देशस्य ऐक्यता साधनीया। बहूनां भाषणे एषः शब्दः प्रयुक्तः भवति, किन्तु ऐक्यता इति शुद्धं रूपं नास्ति, ऐक्यम् इति रूपं शुद्धम्। दार्ढ्यता अशुद्धं रूपं, दार्ढ्यम् इति शुद्धं रूपम्। कश्चन असमीचीनं किमपि कार्यं करोति, तदा अन्यः वदति सा तस्य मौर्ख्यता इति वदति। मौर्ख्यता इति न वक्तव्यं, मौर्ख्यं तावदेव। मूर्खस्य भावः मौर्ख्यम् अथवा मूर्खता अथवा मूर्खत्वं, तथा प्रयोगः। में संस्कृते काठिन्यता नास्ति इति न वक्तव्यं, संस्कृते काठिन्यं नास्ति, काठिन्यं नास्ति, काठिन्यता इति न भवति। एवमेव शौर्यता इति न भवति, शौर्यम्। शूरस्य भावः शौर्यम् अथवा शूरता अथवा शूरत्वम्।
वैरस्यता, विरसस्य भावः वैरस्यता इति प्रयोगः कुत्रचित् श्रूयते, नास्ति। विरसस्य भावः वैरस्यम्। नैपुण्यता, तस्य जनस्य पाठने महती नैपुण्यता अस्ति इति वदामः। न वक्तव्यं नैपुण्यम् इति वक्तव्यं, निपुणता इति वा निपुणत्वम् इति वा वक्तव्यम्। प्रामुख्यता, एतस्यापि अपशब्दस्य प्रयोगं बहवः वयं कुर्मः एव। संस्कृतस्य प्रामुख्यं दातव्यं, न तु प्रामुख्यता, प्रामुख्यम् इति शुद्धं रूपम्। एवमेव वैविध्यता इति न वक्तव्यं, वैविध्यम्। साफल्यता इति अशुद्धं रूपं, साफल्यम् इति शुद्धं रूपम्। प्रावीण्यता इति अशुद्धं, प्रावीण्यम् इति शुद्धम्। नावीन्यता इति अशुद्धं रूपं, नावीन्यम् इति शुद्धं रूपम्। प्रामाण्यता, कमपि प्रयोगं करोमि चेत् अस्य प्रामाण्यता कुत्र इति पृच्छति चेत् प्रामाण्यता न उच्यते अस्माभिः, प्रामाण्यम् उच्यते। प्रामाण्यता इति न वक्तव्यं, प्रामाण्यम्। एवम् आवलिं कृत्वा ग्रन्थकारेण बहवः शब्दाः दर्शिताः सन्ति। वयम् एतादृशान् बहून् प्रयोगान् कुर्मः एव। अतः अन्यानि अपि द्वित्राणि रूपाणि स्मृतानि प्रसङ्गवशात् वदामि। सम्भाषणशिबिरे अस्माभिः आदौ एव षष्ठीविभक्तेः पाठनं क्रियते। किमर्थम् इति प्रश्नं कुर्मः चेत् शिक्षकः उत्तरं वदति, षष्ठीविभक्तेः प्रयोगप्राचुर्यता अस्ति। न वक्तव्यं प्राचुर्यता नास्ति, प्राचुर्यम्। प्रयोगप्राचुर्यम् अस्ति, नाम प्रचुरतया, नाम आधिक्येन प्रयोगः अस्ति इति कारणतः षष्ठीविभक्तिः आदौ पाठ्यते। अतः षष्ठीविभक्तेः प्रयोगप्राचुर्यम् अस्ति। प्रचुरस्य भावः प्राचुर्यम्। स्वतन्त्रस्य भावः भवति स्वातन्त्र्यम्। पुनः स्वातन्त्र्यता इति न, स्वतन्त्रता, स्वतन्त्रत्वम् अथवा स्वातन्त्र्यम् इति रूपाणि। स्वातन्त्र्यता इति न वक्तव्यम्। एवमेव स्वच्छन्दस्य भावः स्वाच्छन्द्यम्। स्वाच्छन्द्यता इति न वक्तव्यम्। विद्वान् अस्ति कश्चन, अहो तस्य कीदृशी वैदुष्यता इति कदाचित् वदेम, न वक्तव्यं। विदुषः भावः वैदुष्यम्। अहो तस्य वैदुष्यम् इति शुद्धः प्रयोगः। एवमेव अत्यन्तं निर्मलं वस्त्रम् अस्ति, अहो वस्त्रस्य नैर्मल्यता इति न वक्तव्यम्, अहो वस्त्रस्य नैर्मल्यम् अथवा निर्मलता, निर्मलत्वम् इति वा प्रयोगः करणीयः। अन्ते लिखति ग्रन्थकारः, वैशिष्ट्यादीनि यथा तथैव विशिष्टता, विशिष्टत्वम् इत्यादीनि रूपाणि अपि साधूनि एव। वैशिष्ट्यता इति न वक्तव्यम्। वैशिष्ट्यम् इति वक्तुं शक्यते, विशिष्टता इति वक्तुं शक्यते, विशिष्टत्वम् इति वा वक्तुं शक्यते। एषः एकः मुख्यः विषयः। साधारणाभ्यासिभिः अस्मादृशैः एषः दोषः क्रियमाणः भवति। किञ्चित् जागरूकैः भवितव्यम् अस्माभिः। अग्रे अस्ति 56तमं पृष्ठम्। वाक्यमस्ति प्रथमं, सः अत्रतः तत्र गतवान्, तत्रतः अन्यत्र गतवान्। वाक्यं कथमस्ति पश्यन्तु। सः अत्रतः तत्र गतवान्,
तत्रतः अन्यत्र गतवान्, अत्रतः तत्रतः इत्येतत् उभयमपि अशुद्धम्। तर्हि किं वक्तव्यम् इति चेत् इतः ततः इति प्रयोक्तव्यम्। गोविन्दः इतः तत्र गतवान्, ततः अन्यत्र गतवान्। इतः ततः इति प्रयोगः करणीयः, अत्रतः तत्रतः इति प्रयोगः न करणीयः। बहूनां मुखात् एषः प्रयोगः श्रूयते। कथं? वयं सम्भाषणशिबिरादिषु एवं पाठनं कुर्मः। विद्यालयः अस्ति, विद्यालयतः, आपणः अस्ति, आपणतः अस्ति, गृहम् अस्ति, गृहतः इति रूपं भवति। एतस्य पाठनं वयं कुर्मः। तं पाठं श्रुत्वा, तत् पाठनं श्रुत्वा ते स्वयमेव विचिन्त्य इतः इत्यर्थे अत्र इति शब्दं जानन्ति, तेन सह तः योजनेन अत्रतः इति रूपं, तत्र इत्यस्य अनन्तरं तः इत्यस्य योजनेन तत्रतः इति रूपं सिद्धं भवति इति स्वयमेव भ्रान्त्या कल्पनां कुर्वन्ति, दोषं कुर्वन्ति। वयमपि कदाचित् वदेम, किन्तु अत्रतः तत्रतः इति न वक्तव्यम्, इतः ततः इति रूपस्य प्रयोगः करणीयः। विवरणं लिखितमस्ति। तस्मिन्निति सप्तम्यन्तात् स्वार्थे, स्वार्थः नाम सप्तमी विभक्ति अर्थ एव स्वार्थः। सप्तम्यर्थे त्रल् प्रत्यये कृते सप्तम्यास्त्रल् इति सूत्रं, तत्र इति रूपं सिद्ध्यति। तत् शब्दः अस्ति, तस्य सप्तम्यन्तं रूपमिदस्ति, तस्मिन् इति रूपमिदस्ति। तस्मिन् अर्थे एव तत्र त्रल् प्रत्ययः विधीयते, तत्र इति रूपं सिद्धं भवति। एवं च तत्र इत्यस्य प्रकृतिः तत् शब्दः एव, तत् शब्दः त्रल्, अनन्तरं तत्र इति रूपं भवति। तसिल् प्रत्ययस्य प्रकृतिः अपि तत् शब्दः एव। अनन्तरं पञ्चम्यास्तसिल् त्रल् प्रत्ययान्तात् सप्तम्यर्थकात् तत्र इत्येतस्मात् तसिल् न विहितः। वयं शालातः गृहतः इत्यादिकं यद्वदामः तद् तसिल् अस्ति तत्। अतः उच्यते त्रल् प्रत्ययान्तात् सप्तम्यर्थकात् तत्र इत्येतस्मात् तसिल् न विहितः। अपितु पञ्चम्यन्तात् तच्छब्दात् विहितः अस्ति सः प्रत्ययः, तसिल् प्रत्ययः। अतः तत्रतः इति असाधु रूपम्। एवमेव सप्तम्यन्तात् एतत् शब्दात् अत्र इति रूपं भवति। तत् त्रल् अनन्तरं तत्र इति रूपम्, एतत् त्रल् अनन्तरम् अत्र इति रूपं भवति। तसिलितु इदमः इतः इति। अत्रापि तसिल् त्रलन्तात् सप्तम्यर्थकात् अत्र इत्येतस्मात् न भवति। तस्मात् कारणात् अत्रतः तत्रतः इत्यादि निरूपाणि न भवन्ति एव। कुत्रतः इत्यपि न भवति। अत्र तद् लिखितं नास्ति, प्रसङ्गवशात् तदपि उच्यते। अत्रतः तत्रतः कुत्रतः इति रूपाणि न भवन्ति। भवान् कुत्रतः आगच्छति इति प्रयोगः न करणीयः। तर्हि इतः ततः कुतः इत्येव रूपाणि, एतद्विषयेपि अवधानं कर्तव्यम्। तत्सदृशः अन्यः शब्दः अस्ति। बालकः गृहस्य उपरि आरूढवान् अस्ति, ततः पतति। तदा कश्चन प्रयोगं करोति, बालकः उपरितः पतति, उपरितः पतति। उपरितः इति अपशब्दः। तर्हि कथं रूपप्रयोगः करणीयः इति चेत् बालकः उपरि पतति,
अथवा उपरिष्टात् पतति इति वा प्रयोक्तव्यम्। बालकः उपरि पतति अथवा उपरिष्टात् पतति इति वा रूपस्य प्रयोगः करणीयः। तर्हि उपरि शब्दः कथं निष्पन्नः भवति इति चेत् ऊर्ध्वशब्दात् सप्तमी पंचमी प्रथमार्थेषु उप इति आदेशः रिल् रिष्टातिलौ च उपर्युपरिष्टात् इति सूत्रेण किञ्चन सूत्रमस्ति, तेन सूत्रेण एवं भवति। तस्मात् उपरि उपरिष्टात् इति शब्दौ पंचम्यर्थकौ एव अपि। पंचम्यर्थकौ अपि इत्युक्ते वस्तुतः सप्तमी विभक्तिरपि भवति, पंचमी विभक्तिरपि भवति, प्रथमा विभक्तिः अपि अर्थः भवति। वयं सामान्यतः सप्तम्यर्थे वदामः बालकः उपरि तिष्ठति, ऊर्ध्वभागे तिष्ठति इति कथयितुं वयं बालकः उपरि तिष्ठति इति वदामः। सप्तम्यर्थे सामान्यतः वदामः। पुस्तकं कुत्र अस्ति? उपरि अस्ति, नाम ऊर्ध्वभागे अस्ति। सप्तम्यर्थं मनसि निधाय वयं वदामः। किन्तु तस्यैव उपरि शब्दस्य पंचम्यर्थोऽपि अस्ति। अतः ऊर्ध्वभागतः इत्यर्थः स्वयमेव सिद्ध्यति उपरि इति प्रयुक्तं चेत् पुनः तसिलः प्रयोगः न आवश्यकः। तसिलः प्रयोगं कृत्वा उपरितः इति प्रयोगः न उचितः। अन्यच्च उपरि शब्दात् तसिल् न विहितः अपि। वयम् उपरि शब्दात् तसिल् कुर्मः इति वयमेव वदामश्चेत् वयं विधानं कर्तुं न शक्नुमः। तो उपरि शब्दात् तसिल् न विहितमपि। बालकः उपरि पतितः इति प्रयोगः कृतः चेत् ऊर्ध्वभागात् इत्यर्थः सिद्ध्यति एव। आरम्भे उदाहरणमुक्तमस्ति, बालकः गृहस्य उपरि गतवान्, ततः पतितवान् चेत् बालकः उपरि पतितवान् इति वदामश्चेदपि अपेक्षितः अर्थः ऊर्ध्वभागात् पतितः इति अर्थः सिद्धः एव। तथापि यदि स्पष्टप्रतीतिः न भवति इति चिन्त्यते चेत्, स्पष्टप्रतीतिः नास्ति इति यदि चिन्त्यते तर्हि उपरिष्टात् इति प्रयुज्यताम्। एषः एकः सरलः मार्गः दर्श्यते। बालकः वृक्षम् आरूढवान्, उपरि गतवान् सः, ततः पतितवान् इत्यर्थे उपरि पतितवान् इति वदामि चेत् स्पष्टं न भवति इति यदि चिन्त्यते तर्हि उपरिष्टात् पतितवान् इति उच्यतां नाम। मध्यमः मार्गः एषः दर्श्यते। उपरि पतितवान् उपरिष्टात् पतितवान् इति अनयोः द्वयोः अपि अर्थः समानः एव। तथापि कुत्रचित् भवान् सप्तम्यर्थमेव स्पष्टीकर्तुम् इच्छति तर्हि उपरि इत्येव प्रयोगं करोतु। कुत्रचित् पंचम्यर्थमेव इतोपि पुष्टीकर्तुं स्पष्टीकर्तुम् इच्छति तर्हि उपरिष्टात् इति प्रयोगः क्रियतां नाम। कन्दुकः उपरिष्टात् अधः पतति, यत्किञ्चित् उपरिष्ट आकाशं पश्यति, उपरिष्टात् किञ्चित् पतति। अतः उपरिष्टात् इति प्रयोगकरणेन अस्माकं संशयस्यापि परिहारः भवति, भ्रमः न भवति। अतः तादृशेषु प्रसंगेषु उपरिष्टात् इत्यस्य प्रयोगः वरम्। अतः लिखति सः अन्ते, स्पष्टप्रतीतिः नास्ति इति यदि चिन्त्यते तर्हि उपरिष्टात् इति प्रयुज्यताम्। अथवा उपरि शब्दमेव परित्यज्य ऊर्ध्वभागात् इति वा प्रयुज्यताम्। अत्र पुनः तसिलन्तं रूपं प्रयोक्तुं शक्यमेव। ऊर्ध्वभागतः
पतितवान् इति वक्तुं शक्यते एव। ऊर्ध्वभागात् इति साक्षात् पञ्चम्यन्तमेव रूपं प्रयोक्तुमपि शक्यते एव। उपरिष्टात् इत्यस्य पञ्चम्यर्थकत्वम् इति, उपरि इत्यस्य सप्तम्यर्थकत्वमात्रकत्वम् इति वा भ्रान्तिः मास्तु। उभयोः अपि सप्तमी पंचमी प्रथमार्थाः सन्ति एव, तथापि भ्रमनिवारणार्थम् एषः मार्गः आश्रयितुं शक्यते इति केवलं मया उक्तमस्ति। तस्य तात्पर्यं तथा न। अर्थद्वयेपि उपरि अर्थत्रयेपि पंचमी सप्तमी प्रथमा तिसृषु विभक्तिषु उपरि इत्यस्य प्रयोगः कर्तुं शक्यते एव। अनन्तरमस्ति विद्यालयतः इत्यत्र तसिल् प्रत्ययः। विद्यालयतः इति रूपं तु साधु, किन्तु अत्र तसिल् इति कथनम् असाधु। विद्यालयतः इत्यत्र तसिल् इत्यस्ति खलु, वाक्यं तु शुद्धं, किन्तु विद्यालयतः इत्यत्र तसिल् प्रत्ययः इति कथनम् असाधु। वस्तुतः अत्र तस् प्रत्ययः, तस् प्रत्ययः न तु तसिल्। तसिल् सर्वनाम शब्दमात्रात् विहितः, न तो सर्वस्मात्। तसिल् इति प्रत्ययः अस्ति, किन्तु सः प्रत्ययः केभ्यः विहितः इति चेत् सर्वनाम शब्दानामेव। सर्वादीनि सर्वनामानि इति कश्चन गणः अस्ति। सर्वा विश्वाडतराडतमा अन्यान्यतरा इत्यादीनि कानिचित् रूपाणि तत्र सन्ति, शब्दाः सन्ति। तेभ्यः तसिल् प्रत्ययः विहितः अस्ति। अतः विद्यालयतः इत्यत्र तसिल् न भवति, तर्हि तस् भवति। आद्यादिभ्यः उपसंख्यानम् इति वार्तिकेन प्रयोगे पंचम्याः तसिः इति सूत्रे, सूत्रमस्ति अनन्तरं वार्तिकमस्ति, एतद्वार्तिकमस्ति, तेन कारणेन तस् प्रत्ययः आयाति। एषः एव सार्वविभक्तिकः तसिः इत्यपि उच्यते। इत्युक्ते विभक्तीनां सप्तसु अपि अर्थेषु एषः तसिः भवति। अतः वस्तुतः विद्यालयतः इति वदति चेत् तस्य सप्तविभक्त्यर्थाः अपि भवितुम् अर्हन्ति, परन्तु वयं सामान्यतः पंचम्यर्थे एव तस्य प्रयोगं कुर्मः। विद्यालयतः आगच्छति, गृहतः गच्छति, एतादृशानि वाक्यानि वयं वदामः। यथा पूर्वं भवतां यदि एकेपि प्रश्नाः सन्ति, तान् प्रश्नान् तगसिंहराजपुरोहितमहोदयाय प्रेषयितुमर्हन्ति। सः उत्तरं वदिष्यति, नो चेत् कदाचित् मयापि उच्येत। एतावता अद्यतनपाठस्य उपसंहारं करोमि। नमो नमः।